यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुत्से गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु 10 वारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा
यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुत्से गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते
यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्ति सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं स
सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः।
यतश्चाविरासीत् जगत् सर्वमेतत् तथाव्यासनो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनानां सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुत्से गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत्
तथाब्जासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समूचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता
तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्ति सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुत्से गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः
सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाव्यासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः।
सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्ति सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुत्से गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु 10 वारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत्सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा
गणेशं नमामो भजामः। यतो दानवा किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समूचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवा
यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्ति सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुत्से गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घा सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षि
सदा तं गणेशं नमामो भजामः। यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः। यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः। यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः। यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा गतो देवश्चान्तर्धानं गतः प्रभो। यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते। यतो भाति सर्वं त्रिधा भेदभिन्नम् सदा तं गणेशं नमामो भजामः। यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता। तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः। यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः। यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः।
यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः सन्तोषिकाः स्युः यतो विघ्ननाशो यतः कार्यसिद्धिः सदा तं गणेशं नमामो भजामः यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः पुनरुत्से गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात् यः पठेन्मासमात्रं तु 10 वारं दिने दिने समोचयेत् बन्धगतं राजवध्यं न संशयः विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात् वाञ्छितान् लभते सर्वानेकविंशतिवारतः यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा गतो देवश्चान्तर्धानं गतः प्रभो यतोऽनन्तशक्तेरनन्ताश्च जीवा यतो निर्गुणादप्रमेया गुणास्ते यतो भाति सर्वं त्रिधा भेदभिन्नं सदा तं गणेशं नमामो भजामः यतश्चाविरासीत् जगत् सर्वमेतत् तथाब्जासनो विश्वगो विश्वगोप्ता तथेद्रादयो देवसङ्घा मनुष्याः सदा तं गणेशं नमामो भजामः यतो वह्निभानो भवो भूर्जलं च यतः सागराश्चन्द्रमा व्योमवायुः यतस्थावरा जङ्गमा वृक्षसङ्घाः सदा तं गणेशं नमामो भजामः यतो दानवाः किन्नरा यक्षसङ्घा यतश्चारणा वारणाः श्वापदाश्च यतः पक्षिकीटा यतो विरुधश्च सदा तं गणेशं नमामो भजामः यतो बुद्धिरज्ञाननाशो मुमुक्षो यतः सम्पदो भक्तः
सिद्धिः सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो यतो भक्तिविघ्नास्तथानेकरूपाः यतः शोकमोहो यतः काम एव सदा तं गणेशं नमामो भजामः। यतोऽनन्तशक्तिः सशेषो बभूव धराधारणेनेकरूपे च शक्तः यतोऽनेकधा स्वर्गलोकाहिनाना सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः सदा नेति नेतीति यत्तां गृह्णन्ति परब्रह्मरूपं चिदानन्दभूतं सदा तं गणेशं नमामो भजामः। पुनरुचे गणाधीशः स्तोत्रमेतत् पठेन्नरः त्रिसन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम् अष्टवारं चतुर्थ्यां तु सोऽष्टसिद्धिरवाप्नुयात्। यः पठेन्मासमात्रं तु दशवारं दिने दिने समूचयेत् बन्धगतं राजवध्यं न संशयः। विद्याकामो लभेद्विद्यां पुत्रार्थी पुत्रमाप्नुयात्। वाञ्छितान् लभते सर्वानेकविंशतिवारतः। यो जपेत् परया भक्त्या गजाननपदो नरः एवमुक्त्वा ततो देवश्चान्तर्धानं गतः प्रभो